हरि ओम ओम नमः शिवाय। अद्य अहम भारतीय संस्कृति स्वरूपस्य विषये किञ्चित् विचाराः प्रस्तुत करोमि। हिंदू संस्कृतेः स्वरूपं किमस्ति? एतस्य प्रधानं लक्ष्यं किमस्ति? एतस्य प्रधानं लक्ष्यम् अस्ति भगवत् प्राप्तिः, देवस्य प्राप्तिः, नारायणस्य प्राप्तिः, शिवस्य प्राप्तिः, भगवत प्राप्तिः, ब्रह्मस्य प्राप्तिः। जीवनस्य जीवनस्य सर्वेषु क्षेत्रेषु व्यापिनी सनातन परंपराया प्रवहन्ति आध्यात्म प्रधान धर्ममयी सुसंस्कृता विचार प्रणाली हिंदू संस्कृति इति कथ्यते। अस्याः संस्कृतेः निर्मला धारा अतीव प्राचीन कालात् अविच्छिन्न रूपेण प्रवहति। अतः हिंदू संस्कृति प्राचीनतमा अपरिवर्तनीया सनातनी भारतीय आर्य संस्कृति वस्तुतः सा मानव संस्कृति रूपा एव। अस्यां संस्कृतौ मानव जीवनस्य प्रधानम् एकमेव च लक्षणम् अस्ति मोक्षः, ज्ञानम् अथवा भगवत् प्राप्तिः। अतः जीवनस्य प्रत्येकं कर्म, प्रत्येकस्य प्रयत्नः तमेव लक्ष्यं मनसि निधाय क्रियते। तस्मादेव पुरुषार्थ चतुष्टये मोक्षस्य अन्तिमं स्थानं धर्मः, अर्थः, कामः, मोक्षश्च। सारतः अर्थकामौ धर्मेण संयमितौ नियंत्रितौ च भवेताम्। धर्मरहितोऽर्थः धर्मरहितश्च कामोपभोगः महत् अनर्थः जनयतः, महत् अनर्थं जनयतः, मानवतां च विनाशयतः। रावणः, वेनः, कंसः, दुर्योधनः इत्यादयः अस्य उदाहरणानि सन्ति। केवलार्थ काम युक्तं जीवनं पशु जीवन तुल्यं। धर्मलोपे मनुष्यः शोवानरवत पतन्तीति भगवते प्रतिपाद्यते। भागवते, श्रीमद्भागवते प्रतिपाद्यते। हिंदू संस्कृति अर्थकामयोः सर्वथा त्यागं न शिक्षयति। तयोः अपि उपयोगिता अस्ति, किन्तु तौ धर्माश्रितौ भवेताम्। हिंदू संस्कृति अर्थकामयोः सर्वथा त्यागं न शिक्षयति, तयोः अपि उपयोगिता अस्ति, किन्तु तौ धर्माश्रितौ भवेताम्। धर्माश्रितौ भवेताम्। वाल्मीकीय रामायणे भगवतः श्रीरामस्य धर्मलक्षणानि निरूपितानि। धर्म एव लोकजीवनं धारयति, तस्मिन् अर्थकामौ अन्तर्भूतौ स्तः। पत्यानुगामिनी भार्या, अतिथि पूजा, धर्मानुकूलाः कामः, सम्यतः व्यवहारश्च धर्मेण संयुक्ताः सन्तः अर्थस्यापि सहायका भवन्ति। यस्मिन् कर्मणि धर्मार्थ कामानां सम्यक् समन्वयः न स्यात्, किन्तु धर्मोत्पत्तिः स्यात्, तत कर्म कर्तव्यम्। धर्मं विहाय केवलार्थ भोग परायणः न प्रशंसनीयाः। परित्यज्यदर्थ कामो यौ स्यातां धर्म वर्जितौ। अतः मनो महाराजः धर्म विरोधिनौ अर्थ कामौ त्याज्यौ इति वदति। सनातन धर्मः मानव जीवनस्य मुख्य आधारः, मार्गदर्शकश्च। धर्माचरणेन परमं कल्याणं प्राप्यते। श्रीमद्भागवतेऽपि मानवस्य परमो धर्मः स एव यः परमात्म प्राप्तये नयति, येन सच्चिदानंद स्वरूपस्य अनुभूतिर्भवति, दुःखमय संसारे पुनरागमनं न भवति। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृतेः स्वभावात् करोति यद्यत् सकलं परस्मै नारायणेति समर्पयेत तत्।
शरीरेण वाचा मनसा इंद्रियैः बुद्ध्या अहंकारेण वा स्वभाववशात् यत् किंचित क्रियते तत् सर्वं परस्मै नारायणाय समर्पणीयम्। यत् करोषि यदश्नासि यज्जुहोषि ददासि यत् यत् तपस्यासि कौन्तेय तत् कुरुष्व मद अर्पणम्। भगवान गीतायाम अर्जुनम प्रति स्वयमेव आज्ञापयति यत् करोषि यद् श्नासि यज्जुहोषि यद् ददासि यत् पश्यसि तत्सर्वं मयि समर्पय। एतादृश समर्पणस्य फलम् अपि उक्तम्। शुभाशुभ फल रूप कर्म बंधनात् संन्यास योगेन मुक्तः सन मनुष्यः भगवन्तं प्राप्नोति। एतदेव हिंदू संस्कृतेः प्रधानं मूलं च स्वरूपम्। सा जीवम् अधः स्थितेः उत्तरोत्तरम् आध्यात्मिकोन्नति प्रति नयति। आध्यात्मिक उन्नति प्रति नयति। प्रत्येकं साधनं विचारः कर्म च आत्मानं परमात्मानः समीपं नेतुम् उपकरोति। मोक्षः जीवनस्य ध्येयम्। अतः हिंदू संस्कृतौ धर्मेण सह जीवनस्य अविच्छिन्नः सम्बन्धः अस्ति। लघुषु महत्सु च सर्वेषु कर्मसु धर्मस्य संगति आवश्यका अस्ति। परमो धर्म भगवत भक्ति तथापि सर्वजनोपयोगिनः केचन धर्मलक्षणाः अपि निरूपिताः सन्ति। वेदः स्मृतिः सदाचारः स्वस्य च प्रियम् आत्मानः। एतत् चतुर्विधं प्राहु साक्षात् धर्मस्य लक्षणम्। वेदः स्मृति सदाचारः स्वस्य च प्रियमात्मनः। वेदः स्मृति सदाचारः शुद्ध आत्मनः स्वप्रियम्। एते धर्मस्य चत्वारि साक्षात् लक्षणानि कथितानि। धृतिः क्षमा दमोस्तेयं शौचम् इंद्रिय निग्रह धीर विद्या सत्यं क्रोधो दशकं धर्मलक्षणम्। धृतिः क्षमा दमः अस्तेयं शौचम इंद्रिय निग्रह धीः विद्या सत्यम अक्रोधश्च एतानि दश धर्म लक्षणानि। श्रीमद्भागवते सत्यम दया तपः शौचम तितिक्षा उचितानुचित विवेकः मनोनिग्रहः इंद्रिय निग्रह अहिंसा ब्रह्मचर्यं त्यागः स्वाध्यायः आर्जवं संतोषः महापुरुष सेवा विषय भोगेषु क्रमशो निवृत्तिः अहंकार युक्त कर्मणां विपरीत फल चिंतनम मौनम आत्मचिंतनम अन्नादीनां प्राणिषु यथा योग्य विभागः सर्वेषु प्राणिषु विशेषतः मनुष्येषु आत्मेश्वर दर्शनम श्रवणम कीर्तनम स्मरणम सेवा अर्चनम वंदनम दास्यम सख्यम आत्मसमर्पणम च धर्मरूपेण प्रतिपादितानि एतानि लक्षणानि विचारयेम यस्यां संस्कृतौ एते धर्मगुणाः स्युः तस्यां जगति कः प्राणी दुखी भवेत्। मनुष्येषु एव न पशु पक्षादिष्वापि आत्मबुद्ध्या व ईश्वर बुद्ध्या समत्वं पश्यन् कथं हिंसकः शोषकश्च भवेत्। गीतायां पंडितः विद्वान् विनीत ब्राह्मणे गवी हस्तिनी शुनि स्वपाके च समदर्शी इति उक्तम्। विद्या विनय संपन्ने ब्राह्मणे गवी हस्तिनी शुनि चैव स्वपाके च पंडिता समदर्शिनः। अत्र शंका भवेत् ब्राह्मण चंडालयोः उभयोरपि मनुष्यत्वात् समदर्शनं कथचित् ग्राह्यं किंतु गज गोशूनां प्रति कथं समान व्यवहारः। उत्तरं समता समान व्यवहारः न किंतु समानात्म दर्शनम्। गवी हस्तिनी शुनि मनुष्ये च एक एव अंतर्यामी परमात्मा वर्तते। अतः तेषां स्वभावानुसारं व्यवहारभेदः भवतु कौर्यं न भवेत्। यथा एकस्य शरीरस्य शिरः हस्तौ पादौ मुखं च भिन्न कार्याणि कुर्वन्ति तथापि सर्वत्र अहम् इत्येकः अनुभवः तथा सर्वेषु जीवेषु आत्मैक्य बुद्धिः संभवति। व्यवहारस्तु यथा योग्यं भिन्नः भवति।
आत्मौपम्येन सर्वत्र समं पश्यति यो अर्जुन सुखम वा यदि वा दुखम स योगी परमो मतः। या स्वात्मोपमेन सर्वत्र सुख दुखे समं पश्यति सा परमो योगी। कदाचित् चिकित्सकस्य शल्य कर्मवत् कठोरं कर्म कर्तव्यं भवेत्, तदापि तत् राग द्वेष लोभ अहंकार वशात् न धर्म बुद्धिया कर्तव्यम्। अर्जुनाय युद्धमपि आज्ञातं, परंतु आशा ममता अहंकार रहितम्। सुख दुख लाभा लाभ जयापजयेषु समत्वेन भगवद दर्पण भावेन च एवं कृतं कर्म बंधकं न भवति। हिंदू संस्कृतेः विशेषोऽयं यत् व्यवहारिक भेदेषु अपि आध्यात्मिकैक्य दृष्टि न लुप्यते। प्रकृतिजन्यनानत्वे परमात्मैकत्व दर्शनम् एव अस्याः वैशिष्ट्यम्। जगत परमात्मनः एव निष्पन्नं, तस्मिन्नेव स्थितं, तस्मिन्नेव लयं याति। अतः स्वकर्मणा तमेव पूजयन् मनुष्यः सिद्धि प्राप्नोति। यतो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ति यत् प्रयत्नाभिः संविशन्ति तद् ब्रह्म। स्वकर्मानुसारं भगवतो विधानात् जीव यस्मिन् वर्णे वा योनौ जन्म गृह्णाति तस्य स्वाभाविकं कर्म एव स्वकर्म स्वधर्मश्च। वर्णधर्मस्य तात्पर्यं स्वाभाविक योग्यतायाः स्वीकारः, तदनुसारं कर्तव्यपालनं च। कश्चिदपि वर्णः स्वभावतः हीनः महान् वा न, सर्वे परस्पर पूरकाः सहयोगिनश्च। समाजे ज्ञानं रक्षणम् उत्पादनं सेवा च सर्वाण्यपि आवश्यकानि। ब्राह्मणस्य ज्ञानबलं, क्षत्रियस्य बाहुबलं, रक्षणशक्तिश्च, वैश्यस्य धनबलं, शूद्रस्य श्रमबलं च समाजस्य आवश्यकशक्तयः। परंपरया एते एकस्यैव भगवद् विग्रहस्य मुख बाहु उरु पाद रूपेण निरूपिताः। स्वकर्मनिष्ठया मनुष्यः सिद्धि प्राप्नोति। नाटक मंडल्यां यह अभिनेता स्वभूमिकां सम्यक् निर्वहति स प्रशंसां लभते। तथा जगन्नाटकेऽपि स्वकर्तव्यस्य सफल पालनेमव श्रेष्ठता। हिंदू संस्कृतौ कर्म पुनर्जन्मयोः सिद्धान्तः प्रत्यक्ष अनुभव सिद्धतया स्वीक्रियते। कर्म फलम् अवश्यं भोक्तव्यम्। कर्मानुसारं पुनः पुनर्जन्म भवति। परमात्म ज्ञानं मोक्षं वा यावत् न प्राप्यते तावत् जन्म मरण प्रवाहः प्रवर्तते। मृत्योः अनन्तरं जीवः सूक्ष्मदेहवमिव अंतरावस्थां प्राप्य कर्मवेगेन अन्यां योनिं गच्छति। शुभाशुभ कर्मानुसारं सुख दुख युक्ताः भिन्नाः जन्मावस्थाः प्राप्यन्ते। कर्म करणे मनुष्यः स्वतन्त्रः, फले तु परतन्त्रः। निषिद्ध कर्मणा दुख प्रदानि अधो लोकानि अशुभयो नयश्च, शुद्ध वैदिक कर्मणा श्रेष्ठ लोका उत्तम मानव योनयश्च प्राप्यन्ते। छांदोग्योपनिषद सदाचारिणां ब्राह्मण क्षत्रिय वैश्यादि श्रेष्ठ योनि प्राप्तिं दुराचारिणां हीन योनि प्राप्तिं च वर्णयति। हिंदू संस्कृतौ वर्ण व्यवस्था सह आश्रम व्यवस्था अपि अस्ति। अस्याः लक्ष्यं त्यागः न भोगः। ब्रह्मचर्ये शिष्यः गुरुसेवया विद्याध्ययनेन इंद्रिय निग्रहेण सरल जीवनेन च आत्मसंयमं शिक्षते। ततः गृहस्थाश्रमं प्रविश्य भोगेषु स्थित्वापि त्यागं साधयति। धनं केवलं स्वार्थाय न, मातापितरौः परिवारस्य समाजस्य धर्मस्य अतिथीनां भगवतः च उपयोगाय कमनीयम्। गृहस्थः अन्येषामाश्रमाणाम् आधारः। गृहस्थः अन्येषाम् आश्रमाणाम् आधारः। यथा सर्वे प्राणिनः वायुमाश्रित्य जीवन्ति तथैव ब्रह्मचारी वानप्रस्थी सन्यासी च गृहस्थेन दत्तेन अन्नेन दानेन सेवया च धार्यन्ते। अतः स्वार्थभोगी न, धर्मपूर्वक जीयित्वा सम्यक् वितरन् गृहस्थः प्रशस्यते। जीवनस्य उत्तरकाले वानप्रस्थेन विषयासक्तिः क्रमशः शिथिलीक्रियते।
अन्ते सन्यासेन सर्वस्वामित्व ममता त्यज्य परमात्मना ऐक्यस्य साधना क्रियते। हिंदू संस्कृतौ विवाहः केवलम् इंद्रिय सुखार्थं कृतः विच्छेद्यः लौकिकः करारः न, अपि तु वैदिक संस्कारैः स्थापितः पवित्रो धर्मबन्धः। धर्मपालनं, कुल परंपरा संरक्षणं, दैव पितृसेवा जीवनस्य नियत पुरुषार्थ साधनं च तस्य प्रयोजनम्। पति पत्न्योः संबंधः स्थिरः पवित्रश्च मन्यते, तस्मादेव दीर्घकालीन निष्ठा आध्यात्मिकानुशासन रूपेण प्रस्तुता अस्ति। हिंदू संस्कृतौ माता पिता गुरु श्रेष्ठ वृद्धाश्च विशेष पूज्याः सेवनीयाश्च। मनुः वदति आचार्यं पितरं मातरं ज्येष्ठं भ्रातरं च तैः पीडितोऽपि न अवमन्येत। आचार्य ब्रह्म रूपः, पिता प्रजापति रूपः, माता पृथ्वी रूपा, ज्येष्ठ भ्राता स्वात्मतुल्यः इति दृष्टिः। अभिवादनशीलस्य नित्यं वृद्धोपसेविना चत्वारि तस्य वर्धन्ते आयुर्विद्या यशो बलम्। यह नित्यं नमस्कारशीला वृद्धोपसेवी च तस्य आयुः विद्या यशः बलं च वर्धन्ते। हिंदू संस्कृतेः केचन महत्वपूर्ण लक्षणानि अत्र दर्शितानि। वस्तुतः सा आध्यात्म प्रधानैव। सा व्यवहार लोकस्य व्यवस्थां रक्षन्ति। न्यायपूर्ण जीवनं मनुष्यत्वम् आंतरिक शुद्धि अंततः मोक्षं च उद्दिश्यति। समीतात् विस्तीर्णं प्रति, स्वार्थात् सेवां प्रति, आसक्तेः त्यागं प्रति, भिन्न दृष्टेः सर्वत्र भगवत दर्शनं प्रति गमनम् अस्याः मुख्य स्वरूपम्। अस्याः महान संस्कृतेः उदयः पवित्रे भारतवर्षे अभवत्, अतः भारतं धन्यम्। गायन्ति देवा किल गीतकानि, धन्यास्तु ते भारत भूमि भागे, स्वर्गापवर्गासद् पद मार्गभूते भवन्ति भूयः पुरुषासुरत्वात्। देवापि गायन्ति भारत भूमौ जन्म लब्धवन्तः धन्याः, सा स्वर्गमोक्षयोः मार्गभूमिः। देवाः अपि मनुष्य जन्मम् अत्र इच्छन्ति, यतः मनुष्यः कर्मणा परमां गतिं प्राप्नुयात्। अहोमीशां किमकारी शोभनं प्रसन्न एषा स्वीदुत स्वयं हरिः। यैर्जन्म लब्धं नृषु भारताजिरे मुकुन्द सेवौपयिकं स्पृहाहीनः। देवा आश्चर्येण वदन्ति एतेषां किं शुभं कृतं, किं स्वयं हरिः येषां प्रसन्नः। यदा भारत भूमौ मनुष्य जन्म एभिः लब्धं यत् मुकुंद सेवाय योग्यम्, अस्माकमपि तादृश जन्मनि स्पृहा अस्ति। भारतवर्षे यज्ञ तपो व्रत दान आदिभिः शुद्ध पुण्यधिकार शीघ्रं प्राप्तुं शक्यते। स्वर्ग सुखमपि पुण्यक्षये नश्यति। अतः देवाः अपि भारत जन्म उच्चतर साधनस्य अवसरं मन्यन्ते। ये जनाः अस्याः संस्कृतेः भव्यं दिव्यं च स्वरूपं सम्यक् अवगच्छन्ति, तेषां महान् दायित्वम् अपि अस्ति। अनुकरणेन विस्मृत्या वा तां न त्यजेयुः। तस्याः सिद्धान्तान् अध्ययनं कृत्वा अर्थं सम्यक् ज्ञात्वा स्वजीवने आचरन्तु। अन्ते प्रार्थना, भगवान् अस्मभ्यं सद्बुद्धिं ददातु, अखिल विश्वस्य मंगलम च करोतु। हरि ओम। ओम नमः शिवाय।